कृष्णवर्णां तु वाराहीं महिषस्तां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्राभयान् वामे सूकरास्यां भजाम्यहम्। नमोऽस्तु देवि वाराहि जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराहि देवि त्वां च नमाम्यहम्। जयवाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिनि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाहो स्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्या स्तम्भिनी ते नमो नमः। जगस्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योग्ये वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मिके फट्रूपेण जयाद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानुवदर्चितायां किं दुष्करं त्वयि सकृत्स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्। ॐ श्रीवाराहि देव्यै नमः। श्रीवराहवदनायै नमः। श्रीवाराह्यै नमः। श्रीवररूपिण्यै नमः। श्रीक्रोडाननायै नमः। श्रीकोलमुख्यै नमः। श्रीजगदम्बायै नमः। श्रीतारुण्यै नमः। श्रीविश्वेश्वर्यै नमः। श्रीशङ्खिन्यै नमः। श्रीचक्रिण्यै नमः। श्रीखड्गशूलगदाहस्तायै नमः। श्रीमुसलधारिण्यै नमः। श्रीहलसकादिसमायुक्तायै नमः। श्रीभक्तानाम् अभयप्रदायै नमः। श्री इष्टार्धदायिन्यै नमः। श्रीघोरायै नमः। श्रीमहाघोरायै नमः। श्रीमहामायायै नमः। श्रीवार्ताल्यै नमः। श्रीजगदीश्वर्यै नमः। श्री अन्धे अन्धिन्यै नमः। श्रीरुन्धे रुन्धिन्यै नमः। श्रीजम्भे जम्भिन्यै नमः। श्रीमोहे मोहिन्यै नमः। श्रीस्तम्भे स्तम्भिन्यै नमः। श्रीदेवेश्यै नमः। श्रीशत्रुनाशिन्यै नमः। श्री अष्टभुजायै नमः। श्रीचतुर्हस्तायै नमः। श्री उन्मत्तभैरवाङ्कस्तायै नमः। श्रीकपिललोचनायै नमः। श्रीपञ्चम्यै नमः। श्रीलोकेश्यै नमः। श्रीनीलमणिप्रभायै नमः। श्री अञ्जनाद्रिप्रतीकाशायै नमः। श्रीसिंहारूढायै नमः। श्रीत्रिलोचनायै नमः। श्रीश्यामलायै नमः। श्रीपरमायै नमः। श्री ईशान्यै नमः। श्रीनीलायै नमः। श्री इन्दीवरसन्निभायै नमः। श्रीघनस्तनसमोपेतायै नमः। श्रीकपिलायै नमः। श्रीकलात्मिकायै नमः। श्री अम्बिकायै नमः। श्रीजगद्धारिण्यै नमः। श्रीभक्तोपद्रवनाशिन्यै नमः। श्रीसगुणायै नमः। श्रीनिष्कलायै नमः। श्रीविद्यायै नमः। श्रीनित्यायै नमः। श्रीविश्ववशङ्कर्यै नमः। श्रीमहारूपायै नमः। श्रीमहेश्वर्यै नमः। श्रीमहेन्द्रितायै नमः। श्रीविश्वव्यापिन्यै नमः। श्रीदेव्यै नमः। श्रीपशूनाम् अभयङ्कर्यै नमः। श्रीकालिकायै नमः। श्रीभयदायै नमः। श्रीबलिमांसमहाप्रियायै नमः। श्रीजयभैरव्यै नमः। श्रीकृष्णाङ्गायै नमः। श्रीपरमेश्वरवल्लभायै नमः। श्रीसुधायै नमः। श्रीस्तुत्यै नमः। श्रीसुरेशान्यै नमः। श्रीब्रह्मादिवरदायिन्यै नमः। श्रीस्वरूपिण्यै नमः। श्रीसुराणाम् अभयप्रदायै नमः। श्रीवराहदेहसम्भूतायै नमः। श्रीश्रोणीवारालसे नमः। श्रीक्रोधिन्यै नमः। श्रीनीलास्यायै नमः। श्रीशुभदायै नमः। श्री अशुभवारिण्यै नमः। श्रीशत्रूणां वाक्स्तम्भनकारिण्यै नमः। श्रीशत्रूणां गतिस्तम्भनकारिण्यै नमः। श्रीशत्रूणां मतिस्तम्भनकारिण्यै नमः। श्रीशत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः। श्रीशत्रूणां मुखस्तम्भिन्यै नमः। श्रीशत्रूणां जिह्वास्तम्भिन्यै नमः। श्रीशत्रूणां निग्रहकारिण्यै नमः। श्रीशिष्टानुग्रहकारिण्यै नमः। श्रीसर्वशत्रुक्षयङ्कर्यै नमः। श्रीसर्वशत्रुसाधनकारिण्यै नमः। श्रीसर्वशत्रुविद्वेषणकारिण्यै नमः। श्रीभैरवीप्रियायै नमः। श्रीमन्त्रात्मिकायै नमः। श्रीयन्त्ररूपायै नमः। श्रीतन्त्ररूपिण्यै नमः। श्रीपीठात्मिकायै नमः। श्रीदेवदेव्यै नमः। श्रीश्रेयस्कर्यै नमः। श्रीचिन्तितार्थप्रदायिन्यै नमः। श्रीभक्तालक्ष्मीविनाशिन्यै नमः। श्रीसम्पत्प्रदायै नमः। श्रीसौख्यकारिण्यै नमः। श्रीबहुवाराह्यै नमः। श्रीस्वप्नवाराह्यै नमः। श्रीभगवत्यै नमः। श्री ईश्वर्यै नमः। श्रीसर्वाराध्यायै नमः। श्रीसर्वमयायै नमः। श्रीसर्वलोकात्मिकायै नमः। श्रीमहिषासनायै नमः। श्रीबृहद्वाराह्यै नमः। श्री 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 वाराही देव्यै नमः। श्री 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 वाराही देव्यै नमः। अस्य श्रीवाराही द्वादशनामस्तोत्रस्य अश्वानन ऋषिः, अनुष्टुप् छन्दः, श्रीवाराही देवता, श्रीवाराही प्रसादसिद्ध्यर्थं सर्वसङ्कटहरण जपे विनियोगः। पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी तथा समयसङ्केता वाराही पोत्रिणी शिवा। वार्ताली च महासेना आज्ञाचक्रेश्वरी तथा अरिग्नी चेति सम्प्रोक्तं नाम द्वादशकं मुने। नाम द्वादशधाभिज्ञा वज्रपञ्जरमध्यगः सङ्कटे दुःखमाप्नोति न कदाचन मानवः। इति श्रीवाराही द्वादशनामस्तोत्रं सम्पूर्णम्। वातानि चिन्दिबिन्दिमर्। घातया घातया मद्रिपुवाहिनीं वाराही वार्तालि चिन्ति बिन्दी मर्दया घातया मद्रिपुवाहिनीं वाराही। चक्रिणी खड्गिनी मुसलिन्यभीतिनी शङ्किनी खेटिनी हलिनी वरदिनी। चक्रिणी खड्गिनी मुसलिन्यभीतिनी शङ्किनी खेटिनी हलिनी वरदिनी। अन्धिनी रुन्धिनी जम्बिनी मोहिनी अन्धिनी रुन्धिनी जम्बिनी मोहिनी स्तम्भिनी मातृपु गति चित्तस्तम्भिनी स्तम्भिनी मातृपु गति चित्तस्तम्भिनी वार्तालि चिन्ति बिन्दी मर्दया घातया मद्रिपुवाहिनीं वाराही। कुटिलदंष्ट्रिणी कपिशत्रिनयनी घनकुचा कुम्भिनी पञ्चमी दण्डिनी। कुटिलदंष्ट्रिणी कपिशत्रिनयनी घनकुचा कुम्भिनी पञ्चमी दण्डिनी। कार्तास्वराम्बरी मेचका देहिनी कार्तास्वराम्बरी मेचका देहिनी श्रीरुद्रनायकी कोलामुखी कुलधर्मसङ्केतपालिनी विषङ्गग्नि कुलधर्मसङ्केतपालिनी विषङ्गग्नि यज्ञेशपालिनी किरीचक्ररथिनी यज्ञेशपालिनी किरीचक्ररथिनी वार्तालि चिन्ति बिन्दी मर्दया घातया मद्रिपुवाहिनीं वाराही।